भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीय संस्कृत संस्थानस्य वेदव्यास परिसरे व्याकरण विभागे अध्यापकः अस्मि। पाठे अस्मिन् एत्येधत्यूत्सु इति सूत्रमधिकृत्य तथा अक्षादूहिन्याम् उपसंख्यानं स्वादीरेरिणोः ततः परं प्रादुहोढोढ्ये शैष्येषु इति त्रीणि वार्तिकानि च अधिकृत्य प्रतिपादयितुमहम् इच्छामि। अस्मिन् पाठे द्रष्टव्याः मुख्यांशाः अस्मिन् पाठे द्रष्टव्याः मुख्यांशास्तु एत्येधत्यूत्सु इति सूत्रार्थः। तदुदाहरणं तत्र एजादित्वम् एत्येधत्योरेव विशेषणं न तु ऊठः इति व्यवस्थापनं। ततः परं विचारः प्रस्तूयते एजादित्वम् एधतेर्विशेषणं न सम्भवति इति। तद्विषयस्य खण्डनं कृत्वा एधतेरपि विशेषणमित्येव अङ्गीकर्तव्यं, तेन प्रेदिधत् इत्यादौ वृद्धिः वार्यते इत्युच्यते। तदुत्तरं प्रेदिधत् इत्यत्र अतिप्रसक्तिर्नास्ति, तस्य शब्दान्तरत्वात् इति माधवमतम् अनूद्य एजादित्वं तत्र विशेषणत्वेन नान्वेति इति प्रतिपाद्य ततः परं दीक्षितः स्वमतं व्यवस्थापयति। तदुत्तरम् अक्षादूहिन्याम् उपसंख्यानम् इति वार्तिकस्थं विचारं, ततः परं स्वादीरेरिणोः इति वार्तिकस्य अर्थं, ततः परं प्रादुहोढोढ्ये शैष्येषु इति वार्तिकस्य अर्थं, तदुदाहरणं च प्रदर्श्य अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषायाः आवश्यकता, तस्या ज्ञापकं, तत्र व्रश्च भ्रश्च इति सूत्रे पृथग्भ्राजिग्रहणं ज्ञापकमिति दीक्षितस्य आशयः। तदुक्त्वा तस्य निराकरणं च क्रियते। अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषाया ज्ञापकं तु संरूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्थं रूपग्रहणम् इति च प्रतिपाद्यते। एते विषयाः अत्र चर्च्यन्ते। तत्र आदौ एत्येधत्यूत्सु इति सूत्रस्य व्याख्यां कुर्मः। एत्येधत्यूत्सु इति हि सूत्रम्। एकं पदम् इदं भवति एत्येधत्यूत्सु इति, अतः एकपदात्मकम् इदं सूत्रम्। आद्गुणः इत्यस्मात् सूत्रात् आत् इति पदं वृद्धिरेचि इति सम्पूर्णं सूत्रं च अत्र अनुवर्तते। एकः पूर्वपरयोः इत्यधिकारे अस्ति इदं सूत्रम्। वृद्ध्यादेशः विधीयते अनेन सूत्रेण। एतिश्च एधतिश्च ऊठ्च इत्येतेषां द्वन्द्वः एत्येधत्यूठः, तेषु एत्येधत्यूत्सु इति अत्र विग्रहः बोध्यः। एतिः इति इनगतौ धातोः स्तिपानिर्देशः, एधतिः इति एधवृद्धौ धातोः स्तिपानिर्देशः। इक्स्तिपौ धातुनिर्देशे इति वार्तिकेन धातौ वक्तव्ये धातोः परत्र स्तिप् प्रत्ययो भवति। तथा च एतिः इत्यनेन इन्गतौ धातुः बोध्यते, एधतिः इत्यनेन एधवृद्धौ धातुश्च बोध्यते। ऊठ् इति वाह ऊठ् इति सूत्रेण सम्प्रसारणसम्यकस्य ऊठः बोधकः। वाह ऊठ् इति सूत्रेण वाहः इत्यत्र वकारस्य ऊठ् आदेशः सम्प्रसारणत्वेन विधीयते च अयम् ऊठ् शब्देन अत्र बोध्यते। एचि इति यदनुवृत्तं तच्च एत्येधत्योरेव विशेषणं न तु ऊठः। असम्भवात् विशेषणमिदम् एचि इति सप्तम्यन्तं वर्णात्मकञ्च, अतः अत्र एन विधिस्तदन्तस्य इति सूत्रेण प्राप्तं तदन्तविधिं बाधित्वा यस्मिन् विधिस्तदादावल् ग्रहणे इति परिभाषया तदादिविधिः।
यत्र विशेषणं सप्तम्यन्तं वर्णात्मकं च भवति तत्र तदन्तविधिः न कर्तव्यः अपितु तदादिविधिः कर्तव्यः इति सा परिभाषा कथयति। अतः तया परिभाषया तदादिविधिः अत्र बोध्यते। तेन एजादौ इणगतौ धातौ परे एजादौ एदवृद्धौ धातौ परे इत्यर्थः संपद्यते। एवं सति अवर्णात् एजादौ इणगतौ धातौ परे एदवृद्धौ धातौ परे ऊठि च परे पूर्वपरयोर् वृद्धिरेकादेशः स्यात् इति सूत्रस्य अस्य अर्थः निष्पद्यते। उप एति एति इति इणगतौ धातोः प्रथमपुरुषे एकवचने रूपम्। इणगतौ धातोः लट् लकारे प्रथमपुरुषे एकवचने लटस्थाने तिबादेशे इति इति जाते कर्तरिषप् इति सूत्रेण शपि धातुरयम् अदादिगणे वर्तते। अतः अधिप्रभृतिभ्यः शपः इति सूत्रेण शपः लुकि इति इति जाते। तिप् प्रत्ययः सार्वधातुकप्रत्ययः सार्वधातुकं प्रत्ययं निमित्तीकृत्य सार्वधातुकार्धातुकयोः इति सूत्रेण इकारस्य गुणे एकारादेशे कृते येति इति रूपम्। एवं च अत्र अस्य धातोः एजादित्वं संभवति च उपएति इत्यत्र अथवा उप एधते इत्यत्र वा। एधते एदवृद्धौ धातुः बहुवादिकः अतः एदवृद्धौ धातुः आत्मनेपदी च। अतः तत्र लट्लकार प्रथमपुरुष एकवचने लटस्थाने तिबादेशे येधु त इति जाते लटस्थाने त आदेशे तिप्तस्जि तिस्सिप्तस्थम इप्पस्मस् ता आताञ्झ था सातान्धम इड्वहिमहिं इति सूत्रेण लटस्थाने त आदेशः भवति अस्य धातोः आत्मनेपदित्वात्। अतः त आदेशे कृते येध त इति जाते कर्तरिषप् इति सूत्रेण शपि येध आत एधत इति जाते टितात्मनेपदानां टेरे इति एत्वे कृते एधते इति रूपम्। एवं च उप एति इत्यत्र वा उप एधते इत्यत्र वा अवर्णात् एजादिः इण् धातुः परत्र वर्तते अथवा एजादिः एध धातुश्च परत्र अस्ति इति कारणात् पूर्वपरयोः अकारस्य एकारस्य स्थाने च वृद्धिरेकादेशे कृते उपैति उपैधते इति रूपं संपन्नं भवति। यत्र एजादित्वं नास्ति तत्र वृद्धिर्नास्ति। यत्र अनयोः धात्वोः एजादित्वं नास्ति तत्र एत्यधत्युत्सु सूत्रेण वृद्धिर्न भवति। उप इतः तत्रैव इणगतौ धातोः लट् लकारे प्रथमपुरुष द्विवचने इतः इति रूपम्। इणगतौ धातोः लटः लट् लटस्थाने तस् आदेशः इ तस् इति जाते शप् शपः च लुक् भवति। अयम् अपित् सार्वधातुक प्रत्ययः अतः सार्वधातुकमपित् सूत्रेण ङिद्वद्भावः ङित्वद्भावात् किङ् इति च इति सूत्रेण गुणनिषेधः इतस् सकारस्य रुत्वे विसर्गे इतः इति रूपम्। तर्हि अत्र एजादित्वं नास्ति इणगतौ धातोः अतः अत्र वृद्धिर्न भवति। उप इतः इत्यत्र एजादिः इण् धातुः परत्र नास्ति इति कारणात् न अत्र अनेन सूत्रेण वृद्धिः अपितु गुण एव उपेतः इति रूपं संपद्यते। अत्र अपरोपि कश्चन विचारः प्रस्तूयते। अस्य सूत्रस्य पररूपगुणापवाद व्यवस्थापनम् आदौ पररूपापवाद व्यवस्थापनं क्रियते। उप एति इत्यत्र वा उप एधते इत्यत्र वा अवर्णात् एच् परत्र अस्ति इति कारणात् वृद्धिरेचि इति सूत्रेणैव वृद्धौ कृतायाम् उपैति उपैधते इति इष्टरूपसिद्ध्या सूत्रेऽस्मिन् एतेधत्योः ग्रहणं मास्तु इति प्रश्नः समुदेति। आदेचि परे वृद्धिरेकादेशः स्यात् इत्यर्थः वृद्धिरेचि इत्यस्य। अवर्णान्तात् उपसर्गात् एङादौ धातौ परे पररूपमेकादेशः स्यात् इत्यर्थः एङि पररूपम् इति सूत्रस्य। यदि सूत्रे अस्मिन् एतेधत्योः ग्रहणं न स्यात् तर्हि उप एति उप एधते इत्यादौ अवर्णान्तात् उपसर्गात् परत्र एङादिः धातुः वर्तते इति कारणात् एङि पररूपम् इति सूत्रेण पररूपं स्यात्। वृद्धिरेचि इति सूत्रेण प्राप्तां वृद्धिं बाधित्वा अतः वृद्धिरेचि इति सूत्रेण वृद्धौ प्राप्तायां तां वृद्धिं बाधित्वा एङि पररूपम् इति सूत्रेण पररूपं भवति। तर्हि उपैति उपैधते इति अभीष्टरूपसिद्धिः न स्यात्। एतेधत्यूत्सु इति सूत्रे रचिते तु अवर्णात् इण् धातोः एद धातोश्च परत्र सत्वात् परमपि पररूपं बाधित्वा अनेन सूत्रेण वृद्धिः भवति। एतावता न पररूपविधायकशास्त्रस्य एङि पररूपम् इत्यस्य वैयर्थ्यम्।
उपयेति इत्यत्रापि पररूप प्रवृत्तौ एत्यधत्युत्सु इतीदं सूत्रं व्यर्थं स्यात्। परन्तु अत्र एत्यधत्युत्सु इति सूत्रेण वृद्धौ कृतायां पररूप विधायक शास्त्रस्य एङि पररूपम् इत्यस्य वैयर्थ्यं तु नास्ति। इण धातु एद धातु व्यतिरिक्ते एङादौ धातौ परे पररूपस्य प्रवृत्तिर्भवति। एवं तस्य उदाहरणं किमिति चेत् प्रएजते, तत्र इन धातु व्यतिरिक्तः एद धातु व्यतिरिक्तः एज्र कंपने धातुः परत्र वर्तते अवर्णान्तात् उपसर्गात्, अतः तत्र पररूपे प्रेजते इति रूपम्। उपओषति तत्रापि एङादिः धातुः परत्र वर्तते, तत्र पररूपे कृते उपोषति इति रूपं च सिद्ध्यति। एवं च प्रएजते उपओषति इत्यत्र इण धातु एद धातु व्यतिरिक्त धातोः अवर्णान्तात् उपसर्गात् परत्रसत्वात् तत्र पररूपे कृते प्रेजते उपोषति इति अभीष्टं सिद्ध्यति। तथा च उपैति उपैधते इति रूपसिद्ध्यर्थम् एत्यधत्युत्सु इति सूत्रे एत्यधत्योः ग्रहणं कर्तव्यमेव पररूपबाधनाय इत्यायाति। ततः परम् अस्य सूत्रस्य गुणापवाद व्यवस्थापनं च उच्यते। इदानीं सूत्रे अस्मिन् ऊठग्रहणं च मास्तु इति आक्षेपः क्रियते। विनापि ऊठग्रहणं पृष्ठौहः विश्वौहः इत्यादीनां रूपाणां सिद्धिर्भवति इत्युच्यते। तत् कथमिति चेत् कथ्यते इदानीं पृष्ठं वहति इत्यर्थे वहश्च इति सूत्रेण वह धातोः ण्विप् प्रत्ययः भवति। पृष्ठ अम् वह ण्वि इति स्थिते उपधा वृद्धौ निप्रत्ययं निमित्तीकृत्य ततः परं निप्रत्ययलोपे उपपद समासे सुब्लुकि पृष्ठवाह इति प्रातिपदिकं सिद्ध्यति। अस्मात् पृष्ठवाह इत्यस्मात् प्रातिपदिकात् द्वितीया बहुवचन विवक्षायां शस् प्रत्यये कृते अनुबंध लोपे च कृते पृष्ठवाह अस् इति जाते भस्यवाह संप्रसारणम् ऊट् स्यात् इत्यर्थकेन वाह ऊठ इति सूत्रेण संप्रसारणत्वेन वस्य ऊठादेशे पृष्ठ ऊ आह अस् इति जाते पूर्वरूपे पृष्ठ ऊह अस् इति जाते एत्येधत्युत्सु इति सूत्रेण अवर्णात् ऊठ परकत्वात् वृद्धौ पृष्ठौहस् इति जाते रुत्वे विसर्गे च कृते पृष्ठौहः इति रूपं संपन्नं भवति। परन्तु पृष्ठवाह अस् इत्यवस्थायां वाह ऊठ इति सूत्रेण संप्रसारणत्वेन ऊठ मास्तु ह्रस्व उकार एव संप्रसारण सम्यकः विधीयताम्। ततः परं पूर्वरूपे पृष्ठ उह अस् इति यदा स्थितिः भवति तदा लुप्त्वं ण्विप् प्रत्ययं प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण प्रत्ययलक्षणेन संपाद्य उकारस्य आर्धधातुकं ण्विप् प्रत्ययं निमित्तीकृत्य पुगन्तलघूपधस्य च इति सूत्रेण गुणे पृष्ठ ओः अस् इति जाते वृद्धिरेचि इति सूत्रेण अवर्णादेच् परत्र वर्तते इति कारणात् वृद्धौ पृष्ठौहस् ततः परं ऋत्वे विसर्गे च कृते पृष्ठौहः इति रूपसिद्ध्या एत्यधत्युत्सु इति सूत्रे ऊठग्रहणं विनैव तद्रूपसिद्ध्या च ऊठग्रहणं तस्मिन् सूत्रे मास्तु इत्याक्षेपः। तस्य समाधानं तु पूर्वोक्तरीत्यैव पृष्ठौहः इति रूपसिद्धिः उभयोः सूत्रयोः ऊठग्रहणं विनैव भवति इति ऊठग्रहणं व्यर्थं सत् असिद्धं बहिरंगमन्तरंगे इति परिभाषां ज्ञापयति। वाह ऊठ इति सूत्रस्थं ऊठग्रहणं असिद्धं बहिरंगमन्तरंगे इति परिभाषां ज्ञापयति। गुणः अन्तरंगः तन्निमित्तक ण्विप् प्रत्ययस्य प्रकृतावेव अन्तर्भावात् संप्रसारणं तु प्रकृत्यपेक्षया बहिर्भूत शस् प्रत्यय निमित्तकत्वेन बहिरंगम्। अतः अंतरंगे गुणे कर्तव्ये बहिरंगस्य संप्रसारण सम्यकस्य उकारस्य असिद्धं बहिरंगमन्तरंगे इति परिभाषया असिद्धत्वात् नात्र लघुपद गुणस्य प्रसक्तिः स्यात्। अतः नापि वृद्ध्या पृष्ठौहः इति रूपसिद्धिः भवितुम् अर्हति। अतः वाह ऊठ इति सूत्रेण ऊठादेशं संप्रसारणत्वेन विधाय तस्मिन् परे गुणस्य प्राप्त्या गुणबाधनाय एत्यदत्युत्सु इति सूत्रे वृद्धि संपादनाय ऊठग्रहणं च कृतं दृश्यते। एवं च एत्यदत्युत्सु इति सूत्रे एत्यदत्योः अपि ग्रहणं च कर्तव्यम् ऊठग्रहणं च कर्तव्यम्। एत्यदत्योः इत्यस्य ग्रहणं तु पररूपबाधनाय ऊठग्रहणस्य प्रयोजनं तु गुणबाधनम् इति ज्ञातव्यम्। ततः परं विचारः प्रस्तूयते अत्र
एजादित्वस्य एत्येधत्योः विशेषणत्व व्यवस्थापनम्। एजादित्वमिति एधतेरपि विशेषणम् इति यदुक्तं तद्वैयर्थ्यम् आपाद्यते। संभव व्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत् इति कश्चन न्यायः वर्तते। यद्वस्तु नाना प्रकारेषु वर्तते, यस्य वस्तुनः नैविध्यं दृश्यते, तस्य वस्तुनः एकविधस्य क्रियायाम् अन्वयाय इतरेषां तत्प्रकार भिन्न प्रकारकस्य तस्य वस्तुनः अन्वयवारणाय विशेषणवाचकस्य प्रयोगः क्रियते। तदानीमेव विशेषणवाचकप्रयोगः सार्थकः भवति इति च अस्य न्यायस्य अर्थः। यथा जलमस्ति, जले वैविध्यं वर्तते। जलं कदाचित् शीतलं भवति, कदाचित् उष्णं च भवति। अतः उष्णं जलमानय इति कथिते आनयनक्रियायाम् उष्णस्य जलस्य क्रियायाम् अन्वयः आनयनक्रियायां, न तु शीतजलस्य। अतः उष्णम् इति विशेषणप्रयोगः अत्र सार्थकः इतरव्यावर्तनाय, शीतस्य जलस्य आनयनक्रियायां व्यावर्तनाय उष्णम् इति विशेषणप्रयोगः सार्थकः दृश्यते। एवमेव शीतं जलमानय इति कथिते तु उष्णजलस्य क्रियायाम् अन्वयव्यावृत्तिः भवति। एवं च विशेष्यं यदा नानाप्रकारकं भवति, विशेष्ये यदि वैविध्यं भवति, तदानीमेव इतरव्यावर्तनाय तत्र विशेषणप्रयोगः सार्थकः भवति। अतः विशेषणप्रयोगः इतरव्यावर्तनाय एव सार्थकः दृश्यते। एवं वह्नौ तादृशवैविध्यस्य अदर्शनात् तत्र व्यावर्तनाय वह्नेः वैविध्याभावात् तत्र विशेषणप्रयोगः सार्थकः न दृश्यते। तत्र तस्य वस्तुनः तत्प्रकारतापन्नस्य असिद्धत्वात् न तत्र शीतं वह्निम् आनय इति वा उष्णं वह्निम् आनय इति वा विशेषणवाचकस्य प्रयोगः न दृश्यते। अतः वह्निः सर्वदा उष्ण एव भवति, तत्र शीतस्पर्शः भवितुं नार्हति। अतः शीतं वह्निम् आनय इति प्रयोगः नैव संगच्छते। एवं उष्णं वह्निम् आनय इति प्रयोगोऽपि न संगच्छते, तद्भिन्नस्य वह्नेः अत्र सत्वात्। एवं च विशेष्ये विशेषणस्य संभवः व्यभिचारश्च भवेत्। अर्थात् विशेष्यं विविधं भवेत्, नाना प्रकारकं भवेत्। तदा एकस्य विशेषणस्य विशेषस्य तद्वस्तुगत विशेषस्य कदाचित् संभवः कदाचित् व्यभिचारः भवेत्। येन विशेषणप्रयोगेन एकस्य व्यावृत्तिः स्यात् इति भवति विशेषणस्य प्रयोजनम्। एवमेव प्रकृते एजादौ इन् धातौ परे वृद्धिः इति कथनेन उप एति इत्यत्र वृद्धिः सिद्ध्यति। अनेजादौ इन् धातौ परे न वृद्धिः, उप इतः इत्यत्र तु गुण एव, तत्र एजादित्वं नास्ति इन् गतौ धातोः। अतः एकत्र उप इतः इत्यत्र वृद्धिवारणाय एजादिः इन् गतौ धातुः यदा परत्र भवति इति कथनं सार्थकं दृश्यते। एवं च एजादित्वस्य इन् धातौ संभवः व्यभिचारश्च वर्तते इति कारणात् तत्र एजादित्वं विशेषणतया अन्वये तत्र सार्थकं दृश्यते। एजादित्वाभावस्थले तस्य धातोः वृद्धिवारणाय एचि इति तद्विशेषणत्वेन उपादानं सार्थकम्। परन्तु एद धातुश्च सर्वदा सर्वत्र एजादिः एव, दशसु अपि लकारेषु अयम् एजादिरेव दृश्यते। च एजादित्वस्य तस्मिन् धातौ अव्यभिचारात् सर्वदा संभवात् तत्र एजादि भिन्नस्थले वृद्धिवारणावश्यकतायाः असत्वात् अत्र एजादित्वम् इति एतद्धातोः विशेषणत्वेन उपादानावश्यकता नास्ति। त एजादित्वं न एतद्धातोः विशेषणम् इति अत्र आक्षेपः वर्तते। अत्र कैयटः किम् अभिप्रैति इति चेत् एधतेरपि विशेषणमेव एजादित्वम् इति वक्तव्यम्। तर्हि प्रश्नः स्यात्, यदि विशेषणं चेत् इतरव्यावर्तनाय एव विशेषणस्य प्रयोगः कार्यः, तर्हि व्यावर्तनं नास्ति चेत् इदं व्यर्थविशेषणम् इत्यायाति। न, तथा नास्ति। अत्र एजादित्वम् इति दलदानेन तत्र एकस्मिन् स्थले वृद्धेः व्यावृत्तिः क्रियते। कुत्र? एवं सति एतद्धातोः एजादित्वं कुत्र व्यभिचरति इति प्रश्नः मनसि उदेति।
तदेतत् कथयति एदधातोः निच् प्रत्यये कृते तस्मात् लुङि माङ् शब्दयोगे तत्रापि नमाङ् योगे इति सूत्रेण आडागम अभाव पक्षे इदिधत् इति रूपं जायते। एदवृद्धौ धातोः निच् अनुबन्धलोपे एध इ ततः परं निजन्तात् लुङ् लकारः लुङस्थाने तिबादेशः लुङं निमित्तीकृत्य चलि प्रत्ययः चलयस्थाने सिचि प्राप्ते निश्री दृश्रुभ्य कर्तरि चङ् इति सूत्रेण चङ् प्रत्ययः चङादेशः। अतः एध इ आ चङि अनुबन्धलोपे एध इ आ ति इति जाते इतश्च इति सूत्रेण इकारलोपे एध इ आत् इति भवति। चङं निमित्तीकृत्य चङि इति सूत्रेण द्वित्वं प्राप्नोति तथा च नौचङ्विपदाया ह्रस्व इति सूत्रेण ह्रस्वश्च प्राप्नोति। तत्र आदौ बहिरङ्गत्वेपि ह्रस्व क्रियते। ह्रस्वे कृते इध इ आत् इति जाते ततः परम् अजादित्वात् अजादेर्द्वितीयस्य इति सूत्र सहकारेण चङि इति सूत्रेण द्वित्वे इदिधि आत् इति जाते। अभ्यासस्य धकारस्य अभ्यासे चर्चा इति सूत्रेण जस्त्वेन इदिधि आत् इति जाते। नेरनिट् इति सूत्रेण नेहे लोपे इदिधत् इति रूपं संपन्नं भवति। माङ् शब्दयोगे आडागम भाव पक्षे तत्र एजादित्वस्य व्यभिचारः दृश्यते। एतदपि माङ् शब्दयोगे एव तदानीमेव आडागमा भावः। नमाङ् योगे इति सूत्रेण माङ् शब्दयोगे आडाटौ न स्तः इति कथ्यते। अतः अत्र माङ् शब्दयोगे आडागम अभावः वर्तते। अन्यथा आडागमे सति अर्थात् माङ् शब्दयोगाभावः नोक्तश्चेत् अत्र आडागमः प्रवर्तेत। आडागमे कृते आटश्च इति सूत्रेण वृद्धौ पुनः ऐदिदति रूपापत्या न तत्रापि एजादित्वस्य व्यभिचारः सम्भवति। अतः माङ् शब्दयोगः तत्र अवश्यं वक्तव्यः। येन नमाङ् योगे इति सूत्रेण आडागम निषेधो भवति, येन तत्र आटस्य इति सूत्रेण वृद्धेः प्राप्तिर्नास्ति इति वारयितुं शक्यते। अन्यथा तत्रापि ऐदिधत् इति रूपापत्या तत्रापि एजादित्वस्य व्यभिचारः प्रदर्शयितुं न शक्यते। एवञ्च पूर्वोक्तस्थले इदिधत् मा भवान् प्र इदिधत् इत्यत्र वृद्धिवारणाय एचि इति एदधातोरपि विशेषणमित्यङ्गीकर्तव्यं। तत्र एजादित्वं व्यभिचरति तत्र वृद्धिवारणाय एचि इति तद्विशेषणमित्यङ्गीकर्तव्यम् इति कैयटः अभिप्रैति। एद इत्यस्मात् निचि ततः लुङि तिपि लुङं निमित्तीकृत्य चलिप्रत्यये चलेः चङादेशे एध इ ति इति जाते। इतश्च इति सूत्रेण इकारलोपे एध इ आत् इति जाते। नौचङ्विपदाया ह्रस्व इति सूत्रेण एकारस्य ह्रस्वेन इकारे नायम् एद् धातुः इत्याशंका अत्र उदेति। ह्रस्वोत्तरं नौचङ्विपदाया ह्रस्व इति सूत्रेण एकारस्य ह्रस्वोत्तरम् अत्र नायम् एद् धातुः इत्याशंका जायते। अतः पुनः एद् धातुः व्यतिरिक्तः इति कारणात् वृद्धेः प्राप्तिरेव नास्ति इत्यापाद्य पुनः एचि इति एद् धातोः विशेषणं मास्तु इत्या पर्यन्तम् आक्षेपः अयं नेयः। तस्य समाधानमुच्यते। एकदेशेन विकृतेपि न एदधातोः परित्यागः अस्य एधत्व परित्यागः नास्ति। अत्र काचित् परिभाषा वर्तते एकदेश विकृतम् अनन्यवत् इति। एकदेशेन विकृतेपि सः न अन्यः भवति। शुनकस्य पुच्छे छिन्नेपि सः शुनक इत्येव अभिधीयते न तु गर्दभः न तु अश्वः इति वा। एवं च एकस्मिन् पदार्थे विकारे संजाते स च पदार्थः अन्यः न भवति वस्त्वन्तरं न भवति इति तात्पर्यम्। अतः तं न्यायमादाय अत्र एद् धातोः एकारस्य इकारे आगतेपि नायम् एद् धातुः इति वक्तुं न शक्यते। तथापि अयम् एद् धातुरेव। अतः प्राप्तिरस्ति। तत्र प्राप्तिवारणाय एचि इति तद्विशेषणम् एद् धातोः विशेषणमित्येव वक्तव्यम् इति। पुनः अत्र अपरः प्रश्नः सञ्जातः यत् अत्र अजादेर्द्वितीयस्य इति सूत्रेण धिशब्दस्य स्थाने दिधिशब्दादेशे युष्मदस्मदोः षष्ठ्यन्त बहुवचने वस्नसोः प्रवृत्त्यनन्तरं तत्र यथा प्रकृति प्रत्यय विभागः कर्तुम् अशक्यः वर्तते तथा अत्रापि धिशब्दस्य स्थाने दिधिशब्दादेशे
एद् धातोः निचश्च पृथक् विभागकरणस्य अशक्यत्वात् एद् धातुः अत्र वर्तते इति प्रतिपादयितुं न शक्यते। अतः पुनरत्र वृद्धेः प्राप्तिरेव न, यतः वयम् अत्र एद् धातुः अस्ति इति प्रतिपादयितुं वयम् अशक्ताः। अतः अत्र वृद्धेः प्राप्तिरेव न इति तत्र वृद्धिवारणाय पुनः एचीति एधतेः विशेषणत्वेन न अंगीकर्तव्यस्य आवश्यकता नास्ति इति पुनराक्षेपः कृतः। तदपि न तदप्ययुक्तमेव। धिशब्दस्य स्थाने दिदिशब्दादेशो नास्त्यत्र। द्विप्रयोगो दुर्वचनं शाष्ठम् इति शाष्ठभाष्ये सिद्धान्तितं वर्तते। अत्र द्वित्वं त्रिः विहितं पाणिनिना। षष्ठाध्याये सकृत्, अष्टमाध्याये द्विः च। षष्ठाध्याये विहितं द्वित्वं धातोर्भवति। द्वित्वम् आदेशरूपद्वित्वं न अपि द्विप्रयोगः दुर्वचनं तत्। अतः तेन अत्र प्रकृतिप्रत्यय विभागः संभवति। अन्यथा अत्रैव नेरनिटीति सूत्रेण निलोपः न स्यात्। पुनरत्र प्रश्नः उदेति एद् धातोः निजन्तात् लुङि अत्र इधि धत् इति रूपमेव न सिद्ध्यति। यतः चङ्परक निचं निमित्तीकृत्य प्रवर्तमानः नौचङ्युपधाया ह्रस्वः इति सूत्रविहितः ह्रस्वः बहिरङ्गः। चङ् निमित्तकं द्वित्वं चङीति सूत्रविहितम् अन्तरङ्गं भवति। अतः अंतरंगशास्त्रस्य प्रथम प्रवृत्ति बोधनात् असिद्धं बहिरंगम अंतरंगेति परिभाषया आदौ द्वित्वे कृते ततः परं ह्रस्वे इदिधत् इति रूपस्य सिद्धिरेव न। आदौ द्वित्वे कृते एधिधि एदिधत् इति रूपं स्यात्, इदिधत् इति रूपं न स्यात् इति। अतः इदिधत् इति रूपम् यदुक्तम् एद् धातोः निजन्ताद् लुङि तदप्यसाधु इति चेत् न। बहिरंगोप्यह्रस्वः अंतरंगं द्वित्वं बाधित्वा पूर्वं प्रवर्तते। अयं विषयः ओण्ड्र धातोः ऋदित्करणेन ज्ञाप्यते। ओण्ड्र धातोः ऋदित्वं नाग्लोपिशास्वृदिताम् इति सूत्रेण उपधाया ह्रस्वप्रतिषेधाय वर्तते। येन ह्रस्वप्रतिषेधेन अभ्यासे ओकारस्य श्रवणं स्यात्। ओ धातोः निजन्तात् लुङि लुङं निमित्तीकृत्य चलिप्रत्यये चलेः चङि चङि इति सूत्रेण द्वित्वं प्रवर्तते। नौचङ्युपदाया ह्रस्व इति सूत्रेण ह्रस्वश्च प्रवर्तते। परन्तु अयं धातुः ऋदित् इति कारणात् ह्रस्वस्य प्रतिषेधो भवति। अतः निशब्दस्य द्वित्वे ओनिनि आत् इति जाते निलोपे ओनिनत् इति रूपं सिद्ध्यति। आडागमे कृते औनिनत् इति रूपं भवति। तर्हि अभ्यासे ओकारस्य श्रवणं यथा स्यात् इत्येतदर्थम् अत्र ऋदित्करणं कृतं। यदि ह्रस्वः आदौ स्यात् तर्हि उनिनत् इति स्यात् माङ् शब्दयोगे आडागमाभावपक्षे। अतः ह्रस्वप्रतिषेधेन ऋदित्करणेन अभ्यासे ओकारस्य श्रवणं स्यात्। अन्यथा औनिनत् इत्यत्र अभ्यासे औकारः न श्रूयेत। परन्तु यदि बहिरङ्गत्वात् ह्रस्वप्रवृत्तेः पूर्वमेव यदि द्वित्वोत्तरम् उपधायां दीर्घस्यैव अभावात् ह्रस्वप्रसक्ते असंभवात् मा ओनिनत् इति रूपे सिद्धे उपधा ह्रस्वप्रतिषेधः व्यर्थः भवति। व्यर्थं सत् बहिरङ्गस्यापि उपधा ह्रस्वस्य प्रवर्तिं बोधयति। यदि ह्रस्वः पूर्वं प्रवर्तेत तर्हि परं द्वित्वं तर्हि अभ्यासे ओकारः न श्रूयेत अपितु उकारः श्रूयेत। अतः तद्वारणाय ओण्ड्रधातोः ऋदित्करणं कृतं वर्तते। तेन नाग्लोपिशास्वृदितामिति सूत्रेण ह्रस्वप्रतिषेधः स्यात्। एवं च एद् धातोः निचि लुङि माङ् शब्दयोगे आडागमाभावे इदिधत् इति रूपं भवत्येव। तत्र वृद्धिवारणाय एचीति एतद्धातोस्य विशेषणमित्येव अङ्गीकर्तव्यम् इत्यायाति। एचि इति अर्थात् एजादित्वम् ऊटश्च विशेषणं भवितुमर्हति इति अत्र पुनः आक्षेपः कश्चन जायते। आङ् पूर्वक अवधातोः क्विपि छोषूडनुनासिके इच्च इति सूत्रेण अवधातो वकारस्य ऊठादेशे वृद्धौ च औः इति रूपम्। आ उ क्विप् इति जाते आङ् इत्युपसर्गः, आ इति अवधातोः अकारः, उ इति अवधातो वकारस्य स्थाने आगतः ऊठादेशः। एवं च आ उ क्विप् इति जाते क्विपः निवृत्तौ अकारस्य ऊकारस्य च गुणे आ ओ इति जाते ततः परं वृद्धौ कृतायाम् औः इति रूपम्। अत्र पूर्वान्तवद्भावेन ऊठ्त्वम् आदाय
अस्याम् अवस्थायाम् ऊटः एजादित्वस्य सम्भवः अस्त्येव, अतः एजादित्वम् ऊटस्य विशेषणमेव इति तन्न। एवं सति पृष्ठौहः इत्यत्र वृद्धिर्न स्यात्, तत्र तस्य एजादित्वाभावात् अत्र च वृद्धिः स्यात् इति। किंच एतादृशानां लक्ष्याणाम् अनभिधानमेव अत्र बोध्यम्, यतः एतादृशस्य लक्ष्यस्य भाष्यकारेण कुत्रापि अनुक्तत्वात् एतदर्थं प्रयोजनस्य अप्रदर्शितत्वात्। एवं च एजादित्वम् एत्येधत्योः विशेषणं न तु ऊटः इति दीक्षितः। एतद्विरुद्धं माधवमतमत्र अनुद्य तत् खण्डयति ग्रन्थकारः। तत्र आदौ माधवमतं निरूप्यते। मा भवान् प्रेदिधत् इत्यत्र अतिप्रसङ्गः नास्ति। न्यन्तस्य निजन्त धातोः एधि इत्यस्य केवलाद् धातोः एद् धातोः भिन्नत्वात् केवलेन धातुना निजन्तस्य ग्रहणं न भवति। एत्येदत्यूत्सु इत्यस्मिन् सूत्रे केवलम् एधतेः ग्रहणात् कृतनिचः एद् धातोः तेन ग्रहणं न भवति। अतः अत्र निजन्तस्थले वृद्धेः प्राप्तिरेव न इति माधवः अभिप्रैति। पूर्वोक्ताद् विषयात् अस्य विषयस्य किं वैलक्षण्यं? पूर्वत्र इदिददिति रूपमेव अप्रसिद्धम् इति। माधवमते तु इदिददिति रूपस्य प्रसिद्धिर्वर्तते, परन्तु प्राप्तिर्नास्ति इति मात्रं वैलक्षण्यं। च केवलेन धातुना निजन्तस्य धातोः ग्रहणं न इति कारणात् अत्र केवलस्य एध धातोः ग्रहणात् तस्मिन् परे एव वृद्धिः इति कारणात् एधयतेः परे वृद्धिर्नास्ति इत्यभिप्रैति माधवः। एवं च केवलेन धातुना निजन्तस्य धातोः ग्रहणं न इत्यस्मिन् विषये प्रमाणं च प्रदर्शयति माधवः। नभा भू पू कमि गमि प्यायी वेपाम् इति सूत्रम्। तस्मिन् सूत्रे वार्तिकं दृश्यते न्यन्तानां च भादीनाम् उपसंख्यानम् इति। इदं वार्तिकमेव अत्र केवलेन धातुना नन्यधिकस्य ग्रहणं भवति इति। किं कथ्यते अनेन वार्तिकेन? नभा भू पू कमि गमि प्यायी वेपाम् इति सूत्रेण एतेभ्यः धातुभ्यः परस्य कृत्स्थस्य नस्य णत्वं निषिध्यते। नभा भू पू कमि गमि प्यायी वेपाम् इति सूत्रेण एतेभ्यः धातुभ्यः परस्य कृत्स्थस्य नस्य णत्वं निषिध्यते। तत्र न्यन्तस्थलेपि अयं निषेधः वक्तव्यः इति वार्तिकस्य आशयः। केवलेन न्यधिकस्यापि ग्रहणे न्यन्तस्थलेपि सूत्रेणैव निषेधसिद्ध्या वार्तिकं व्यर्थं भविष्यति। अतः व्यर्थं सत् केवलेन न न्यधिकस्य ग्रहणम् इति बोधयति इति ज्ञापयति इदं वार्तिकम् इति एकं प्रमाणं प्रदर्शयति। अपि च द्वितीयं प्रमाणं च कथयति। तद्धि उपसर्गा चुनोति सुवति स्यति स्तौति स्तोभति स्था सेनय सेध सिच संज स्वञ्जाम् इति हि सूत्रम्। अनेन सूत्रेण उपसर्गस्था निमित्तात् परेषाम् एतेषां धातूनां सस्य मूर्धन्यादेशः विधीयते। तत्र भाष्ये अभिशावयति इत्युदाहृतम्। तत्र प्रश्नः कृतः अभेः अर्थात् अभि इत्युपसर्गस्य सुनोतिना सह सम्बन्धात् सुनोतेरेव सस्य मूर्धन्यादेशो भवति। अभिशावयति इत्यत्र कथं षत्वम् इति प्रश्नः कृतः। तस्य समाधानं भाष्यकारेण इत्थमुक्तम्। अभि इत्युपसर्गस्य सुनोतिं प्रत्येव अन्वयः, न तु शावि इति न्यन्तेन सह। अतः सुनोतिना सह प्रति उपसर्गत्वात् अभेः तन्निमित्तक षत्वसिद्धौ न किंचित् बाधकमिति। आभ्यां प्रश्न समाधानाभ्यां स्पष्टं प्रतीयते न केवलेन धातुना न्यधिकस्य ग्रहणम् इति। सुनोतेः विहितं षत्वं सावेः कथम् इति प्रश्ने केवलेन न्यधिकस्य ग्रहणं नास्ति इति वक्तव्यम्। अस्तु प्रश्नः कदाचित् केवलेन न्यधिकस्य ग्रहणं भवति इति अज्ञात्वा कृतः स्यात्। समाधानं किं वक्तव्यमासीत् भाष्यकारेण? आम्, केवलेन न्यधिकस्य ग्रहणं भवति, अतः सुनोतेः विहितं षत्वं सावि इत्यत्र च प्रवर्तते एव इति वक्तव्यं। परन्तु समाधानं तथा नोक्तम्। अभेः केवलेन धातुना सम्बन्धं प्रतिपाद्य षत्वं साधितम्। एवं च आभ्यां प्रश्नसमाधानाभ्यां च अयं विषये स्पष्टतामेति केवलेन न न्यधिकस्य ग्रहणम् इति। च आभ्यां द्वाभ्यां प्रमाणाभ्यां केवलेन न्यधिकस्य ग्रहणं नास्ति इति व्यवस्थाप्य एधतिना च कृतनिचः एधतेः ग्रहणाभावात् प्रेदिदत् इत्यत्र अतिप्रसङ्गः न इति प्रतिपादितं माधवेन। तत्र केवलेन न्यधिकस्य ग्रहणे प्रमाणे प्रदर्शिते तस्य च खण्डनमकरोत् माधवः।
तद्धि हेरचङि इति सूत्रम् अभ्यासात् परस्य हिनोतेः हस्य कुत्वं स्यात् न तु चङि इति तदर्थः। चङ तु निजन्ताद् लुङि परे भवति, केवलस्य विहितं कुत्वं निजन्तस्थले चङि परे कथं स्यात् यदि केवलेन न्यधिकस्य ग्रहणाभावे। अतः चङि परे हिनोतेः विधीयमान कुत्वनिषेध एव तत्र केवलेन न्यधिकस्य ग्रहणे प्रमाणम् इत्याक्षिप्तम्। तत्र माधवः समादधाति तच्च ज्ञापकं कुत्वमात्र विषयकम्, कुत्व विधायक स्थले केवलेन न्यधिकस्य ग्रहणे प्रमाणं स्यात् न तु सर्वत्र इति। अतएव वार्तिकमिदं संगच्छते हेश्चङि प्रतिषेधानर्थक्यम् अंगान्यत्वात् ज्ञापकं तु चङः अन्यत्र न्यन्तेऽपि कुत्वाभावस्य इति। माधवेन तत् प्रमाणं विघटितं वर्तते। तथा च पूर्वोक्तवत् केवलेन न्यधिकस्य अग्रहणात् प्रेदिदत् इत्यत्र च नाति प्रसक्तिः। अतः एचि इति एदतेरपि विशेषणमिति नाङ्गीकर्तव्यम् इति माधवस्य आशयः। एतदुत्तरं माधवस्य अभिप्रायस्य खण्डनं भवति। अत्र दीक्षितः माधवोक्तिं खण्डयति। केवलः धातुः भिन्नः स्यात्, निज्विशिष्टः धातुः भिन्नः स्यात्, उभयोः भिन्नत्वेपि शब्दान्तरत्वेपि धातोः परत्र निचि कृते प्रकृतिभागस्य तत्रोपलब्धिः भवत्येव, न सः अंशः व्यपगच्छति कदापि। अतः एद् धातोः निचि प्रकृतिभागस्य एद्रूपत्वं न व्यपगतम्। अतः एद् धातुः परत्र अस्ति इति कारणात् प्रेदिदत् इत्यत्र च एजादित्व विशेषणाभावे अतिप्रसंगः स्यादेव। प्रकृत्यंशे तद्धातुत्वं न हीयते इति तत्रापि प्राप्तिरस्ति इत्येव अर्थः। तत्र माधवोक्तं प्रमाणद्वयमपि खण्डयति। तत्र द्वितीयं प्रमाणं यदुक्तं तस्य खण्डनम् आदौ। अभिशावयति इत्यत्र सुनोतेः प्रकृत्यंशस्य अनपायात् शक्तस्य प्राप्तिरस्ति तत्र तद्भाष्यं च एतत् संदर्भे एव प्रमाणं न तु केवलेन न्यधिकस्य अग्रहणे। अतएव तत्र सूत्रे वार्तिककृता उक्तं सिद्धं तु अवयवानन्यत्वात् इति। अवयवः तत्र प्रकृत्यंशः धातुः न भिद्यते, अतः षत्वं प्रवर्तते एव इति तदर्थः। इत्थं द्वितीयं प्रमाणं खण्डितं। प्रथमस्य प्रमाणस्य खण्डनम् इत्थं विशिष्टस्य शब्दान्तरत्वेपि धातोः निचि कृते प्रकृतिभूतस्य धातोः कृत् प्रत्ययस्य च निचा व्यवधानात् कृतः नस्य नत्वे अप्राप्ते नत्व संपादनाय वार्तिकं तत्संगच्छते। एवं च तद्वार्तिकमपि निज विशिष्टस्थले प्रकृत्यंशस्य सत्त्वप्रतिपादकमेव इति ग्राह्यं, न तु केवलेन न्यधिकस्य अग्रहणे। एवं च प्रेदिदत् इति लक्ष्ये एचीत् एत्येदत्योः विशेषणाभावे अतिप्रसंगः स्यादेव, तद्वारणाय एचीति तद्विशेषणमित्येव स्वीकार्यम् इति दीक्षितः स्वमतं व्यवस्थापयति। इत ऊर्ध्वम् अक्षादूहिन्याम् उपसंख्यानम् इति वार्तिकस्य व्याख्या क्रियते। अक्षादूहिन्याम् उपसंख्यानम् इति हि वार्तिकम्। अक्षशब्दात् ऊहिनी शब्दे परे गुणे प्राप्ते वृद्धिः विधीयते अनेन वार्तिकेन। ऊहः अस्यास्ति इति ऊहिनी। अत इनि ठनौ इति सूत्रेण ऊह शब्दात् मत्वर्थीयः इनि प्रत्ययः ऊहिनी इति रूपं सिद्ध्यति। अक्ष ऊहिनी इत्यवस्थायां गुणं बाधित्वा अनेन वार्तिकेन वृद्धौ कृतायाम् अक्षौहिणी इति रूपम्। अत्र पूर्वपदात् संज्ञायाम् अगः इति सूत्रेण ऊहिनी शब्दे नकारस्य नत्वं प्रवर्तते। अक्षौहिणी इति संज्ञा वर्तते, अतः अत्र तेन सूत्रेण नत्वम्। अक्षौहिणी इति परिमाण विशेष विशिष्ट सेनायाः संज्ञा वर्तते। अतः यत्तु प्राचा अक्षाणामूहः समूहः सः अस्ति अस्याः इति विगृहीतं तन्न। तादृश विग्रहे षष्ठी तत्पुरुष समासाश्रयने अक्षौहिणी इति एवं रूपं नैव सिद्ध्येत्, अंतरंगेन गुणेन बाधात्। अपवादभूताया वृद्धेः अक्षशब्दस्य ऊहिनी शब्देन समासे लब्धावकाशत्वात्। अतः तादृश विग्रहे अक्षौहिणी इति रूपस्य सिद्धिरेव नास्ति। अतः प्राचोक्तं तद् नादर्तव्यम्। स्वादिरेरिणोः इत्यपरं वार्तिकम्। स्वशब्दात् ईर ईरिन् अनयोः शब्दयोः परयोः गुणे प्राप्ते वृद्धिः विधीयते अनेन वार्तिकेन। ईरिन् इति प्रातिपदिकग्रहणात् लिंगविशिष्ट प्रातिपदिकग्रहणे लिंगविशिष्टस्यापि ग्रहणम् इति परिभाषाबलेन ईरिणी शब्दे परे वृद्धिः ईरिन् शब्दे परे च वृद्धिः इति लिंगविशिष्ट बोधक प्रत्यय विशिष्टे परे च वृद्धिः इति कैश्चिदुक्तम्। तत्र ईरिणी शब्देपि ईरिन् शब्दस्य अवशेषात् तत्रापि सिद्धिरेव भवत्येव वृद्धेः प्राप्तिर्भवत्येव इति कारणात् तां परिभाषाम् आदाय अत्र वृद्धिः साधनीया इति न निर्बन्धः। स्वादिरेरिण्योः इति पाठस्तु अपपाठः भवति। स्व ईरः स्व ईरी स्व ईरिणी इत्येतेषु स्थलेषु
गुणे प्राप्ते गुणं बाधित्वा वृद्धौ कृतायां स्वैरः स्वैरी स्वैरिणी इति त्रीणि रूपाणि सिद्ध्यन्ति। स्वैरिणी इत्यत्र तु ङीपः पूर्वभागं प्रकृतिभागं स्वैरिन् ईरिन् इति प्रकृतिभागम् आदाय वृद्धिः बोध्या लिङ्गविशिष्टपरिभाषायाः सञ्चारस्तु निष्फलः भवति। इत ऊर्ध्वं प्रादुहोडोड्ये शैष्येषु इति वार्तिकम् अधिकृत्य प्रस्तूयते। प्रादुहोडोढ्ये शैष्येषु इति हि वार्तिकं प्रशब्दात् ऊह ऊढ ऊढि एष एष्य इत्येतेषु शब्देषु परेषु वृद्धिः विधीयते अनेन वार्तिकेन गुणे प्राप्ते गुणं बाधित्वा। प्रशब्दात् ऊह ऊढ ऊढि एतेषु शब्देषु परेषु गुणे प्राप्ते गुणं बाधित्वा अनेन वृद्धिः भवति। प्रौहः प्रौढः प्रौढिः इत्येवं रूपाणि सिद्ध्यन्ति। प्रशब्दात् एष एष्य इत्यनयोः शब्दयोः परयोः एङि पररूपम् इति पररूपं बाधित्वा अनेन वार्तिकेन वृद्धिः भवति। प्रैषः प्रैष्यः इति रूपसिद्धिर्भवति। अत्र कश्चन विचारः प्रस्तूयते। प्रशब्दात् ऊढशब्दे परे वृद्धिः विधीयते च प्रशब्दात् यदा ऊढवान् शब्दः परत्र भवति तदानीमपि प्रशब्दात् परत्र ऊढशब्दस्य सत्वात् ऊढ इत्येतस्याः आनुपूर्व्याः सत्वात् तत्रापि प्रौढवान् इति रूपं भवतु इत्याक्षेपः। तन्न अर्थवद्ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया सः दोषः परिहृतः भवति। बहुधातोक् तप्रत्यये कृते ऊढशब्दः निष्पद्यते। बहुधातोक् तवतु प्रत्यये कृते ऊढवान् शब्दः निष्पद्यते इति ऊढशब्द ऊढवान् शब्दयोः भेदः। अर्थवतः शब्दस्वरूपस्य ग्रहणे तदेव शब्दस्वरूपम् अनर्थकं यत्र तस्य ग्रहणं नास्ति इति परिभाषेयं बोधयति। एवं सति वार्तिके अर्थवान् ऊढशब्दः गृहीतः। सः शब्दः ऊढवान् इत्यत्र वर्तमानः ऊढशब्दः अनर्थकः। ऊढवान् शब्दस्य एकदेशभूतः सः ऊढशब्दः निरर्थको भवति। अत्र वार्तिकोक्त ऊढशब्देन सार्थकस्य ऊढशब्दस्यैव ग्रहणात् ऊढवान् शब्दैकदेशस्य ऊढशब्दस्य निरर्थकत्वेन न तस्य ऊढशब्दस्य वार्तिकोक्त ऊढशब्देन ग्रहणम्। अतः तस्मिन् ऊढशब्दे परे वृद्धिर्नास्ति। प्रऊढवान् इत्यत्र गुण एव न तु वृद्धिः। प्रोढवान् इत्येव तत्र रूपम्। अस्याः परिभाषायाः ज्ञापकं भवति। भ्रश्च भ्रज सृज मृज यज राज ब्राजच्छशांशः इति सूत्रे पृथक् ब्राजिग्रहणमेव। अस्याः परिभाषायाः असत्वे सूत्रोपात्तेन अर्थवतः निरर्थकस्य च उभयोः ग्रहणसम्भवे सूत्रे अस्मिन् राजग्रहणेनैव तदेव शब्दस्वरूपम् अनर्थकं यत्र तस्यापि ग्रहणं स्यात्। अतः तेन राजग्रहणेनैव तदनर्थकं यत्र भ्राज इत्यत्र तस्य ग्रहणसम्भवे पुनः ब्राजग्रहणं व्यर्थं सत् इमां परिभाषां ज्ञापयति। एवञ्च अर्थवतः राजधातोः ग्रहणात् सूत्रेऽस्मिन् तदेव शब्दस्वरूपम् अनर्थकं यत्र ब्राज इत्यत्र तस्य अनेन राजग्रहणेन ग्रहणं न भवति अनया परिभाषया। अतः ब्राजधातोश्च षत्वसिद्धये पृथक् ब्राजग्रहणं सार्थकं जातम्। तत्र पुनरत्र आक्षेपः उदेति। ब्राजधातुः द्वौ वर्तेते, द्वौ उपदिष्टौ वर्तेते। एकः फणादिगणान्तर्भूतः, अपरः फणादिबहिर्भूतः। फणादेरेव ब्राजधातोः षत्वमिष्टं, तत्र बिभ्राट् इति रूपमिष्टं। फणादिभिन्नस्य कुत्वेन बिभ्राक् इति रूपमिष्टम्। एवं सति फणादिभिन्नस्य षत्ववारणाय फणादिराजधातुना साहचर्यात् फणादेः भ्राजतेः षत्वं सिद्ध्यति। अन्यथा राजधातुना उभयोः ब्राजधातोः ग्रहणे प्रसक्ते उभयत्रापि षत्वे अनिष्टं स्यात्। अतः फणादेरेव ब्राजतेः षत्वसिद्धये राजधातुना साहचर्यरूपनियामकेन भ्राजधातुः अत्र गृहीतः। अतः ब्राजतेः ग्रहणं न व्यर्थमिति चेत् सत्यम्। उच्यते अस्य समाधानं। तच्च रूपद्वयमपि व्रश्चादिसूत्रे राज् इति पठित्वा ऋकारानुबन्धसहितस्य राज इति शब्दस्वरूपस्य षत्वविधानेन साधयितुं शक्यम्। फणादिः ब्राज धातुः ऋकारानुबन्धसहितः टुब् ब्राज्दीप्तौ इति। फणादि व्यतिरिक्तः न ऋदित्। अतः ऋदितः राजधातोः षत्वविधानेन फणादौ अन्तर्भूतस्य भ्राजधातोरेव राज शब्दस्वरूपस्य ऋदित्वात् तस्यैव षत्वं सिद्ध्यति। फणादेः ब्राजतेः षत्वं सम्पद्यते, तद्भिन्नस्य षत्वं वार्यते, तस्य तु कुत्वमिति रूपद्वयमपि सिद्ध्यति इति नात्र दोषः। अत इदं पृथक् ब्राजिग्रहणं परिभाषाया अस्याः सत्वे प्रमाणं भवितुमर्हति इत्युक्तम्। वस्तुतः अस्या परिभाषाया ज्ञापकं तु स्वरूपं शब्दस्य अशब्दसंज्ञा इत्यत्र रूपग्रहणमेव। व्रश्चादिसूत्रे राज इति पठित्वा हृदितः ब्राजतेः एव षत्वं भवति इत्युच्यते।
तर्हि अनुबन्धनिर्देशेन विहितस्य कार्यस्य यङ्लुकि निषेधबोधनात् स्थिपाशपानुबन्धेन निर्दिष्टं यद्गणेन च यत्रैकाज्ग्रहणं चैव पञ्चैतानिन यङ्लुकि इत्यनेन वार्तिकेन अनुबन्धनिर्देशेन विहितस्य कार्यस्य यङ्लुकि निषेधबोधनात् राजधातोः यङ्लुकिशत्वं न स्यात्। तर्हि राराष्टीति रूपं न स्यात् इति चेत् न तस्य वार्तिकस्य अनित्यत्वात् भाष्ये अनुक्तत्वाच्च। अतः दीक्षितोक्तं ज्ञापकं संगच्छते इत्यायाति। परन्तु अत्र शब्दरत्नकारः विप्रतिपद्यते दीक्षितोक्तं ज्ञापकं न युक्तम्। अत्र सूत्रे धातुग्रहणम् अनुवर्तते व्रश्च भ्रश्ज इत्यस्मिन् सूत्रे। तथा च व्रश्चादिसाहचर्येण च धातुसम्यकराजेः ग्रहणात् भ्राजदात्वेकदेशस्य राजशब्दस्वरूपस्य धातुत्वाभावात् न तस्य शत्वं स्यादिति अतिरिक्तं ब्राजिग्रहणम् आवश्यकमेव। किंच ब्राजन्तर्गतस्य राजेः न हृदित्वं तस्य समुदायं प्रति ब्राजशब्दं प्रत्येव अनुबन्धत्वात्। राज्र इत्युक्तेऽपि फनादिभिन्नस्य ब्राजते ग्रहणापत्या उभयत्र शत्वमेव स्यादिति अनिष्टं स्यात्। अतः दीक्षितोक्तम् इदं ज्ञापकं नादर्तव्यम्। अपितु अस्या परिभाषाया ज्ञापकं तु स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रे वर्तमानं रूपग्रहणमेव इति बोध्यम्।